आरम्भं कुर्मः किल मुखं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। प्रियांसः छात्राः, मया तावत् बारम्बारम् उच्यते यत् भवतां महत् सौभाग्यमस्ति। अस्मात् कारणात् महत् सौभाग्यमस्ति यत् अत्र तावत् पाठयितुम् अध्यापकाः अपि समागच्छन्तः वर्तन्ते। ये पाठयितुम् आगताः सन्ति वा आगमिष्यन्ति ते तु प्रसिद्धाः वैयाकरणाः सन्ति एव, तथा च ये विशिष्टं व्याख्यानं दातुम् आगच्छन्ति तेषां महत् तपः विद्यते व्याकरणशास्त्रे। तादृशाः सन्ति अस्माकं समेषाम् अग्रजाः, अथ च गुरुकल्पः अपि वक्तुं शक्यते। यतोहि तावत् मत्पर्थीयप्रकरणं कदाचित् मया एतेषां पार्श्वे अधीतमस्ति, अतः तादृशाः तावत् गुरुकल्पाः अपि एते वर्तन्ते। एते न केवलं व्याकरणशास्त्रे कृतभूरिपरिश्रमाः वर्तन्ते, एतेषां न्यायशास्त्रेपि गतिः अस्ति, मीमांसाशास्त्रेपि गतिः अस्ति, तथा च यथा अस्माभिः श्रमः न विहितः व्याकरणशास्त्रे तादृशः श्रमः विहितः अस्ति, तथा तादृशी सेवा गुरूणां सेवा कृता अस्ति। आचार्यैः महाभाष्यकारेण यानि विशेषणानि ऋषीणां कृते दत्तानि सन्ति तानि सर्वाणि अपि विशेषणानि अत्र संघटन्ते। यथा परावरज्ञाः, भवन्तः जानन्ति एव, परावरज्ञाः विदितवेदितव्याः अधिकतयाथा तथ्याः ऋषीणां एतानि विशेषणानि कृतानि सन्ति महाभाष्यकारेण। तानि सर्वाणि अपि विशेषणानि अत्र संघटन्ते। तादृशाः आचार्याः विशिष्टं व्याख्यानं दातुं अत्र तावत् समागताः सन्ति इति न केवलं भवतामेव सौभाग्यमस्ति, अस्माकमपि मदीयमपि सौभाग्यमस्ति। अतः अहमपि अत्र साक्षात् उद्दिश्य तावत् श्रोष्यामि। तथा च वाक्यपदीयकारोऽपि ब्रूते, भर्तृहरिः ब्रूते, अतीन्द्रियान् असंवेद्यान् पश्यन्त्याक्षेण चक्षुषा। केचन विषयाः भवन्ति ये तावत् अलौकिक चक्षुषा एव ज्ञातुं ते विषयाः ज्ञातुं भवन्ति। तथा च तादृशम् अलौकिकं चक्षु अपि विद्यते, लौकिकं चक्षु अपि विद्यते। अतः तावत् तपः अपि विद्यते। एते तपस्विनः सन्ति। वास्तविक सन्तः एतादृशाः एव भवन्ति। एतादृशं तपः कृत्वा अत्र एते समागताः वर्तन्ते। अतः आचार्याणां तावत् भूयो भूयो स्वागतम् अभिनन्दनं कुर्मः परिसरपक्षतः, स्वपक्षतश्च। तथा च कार्तज्ञमपि विनिवेदयामि, यतोहि अस्मिन् आतपकाले महत् राजस्थाने तावत् न बहवः तावत् उक्तवन्तः यत् इदानीं तु बहु आतपः अस्ति, मया आगन्तुं न शक्यते, इतः एव आन्लैन् माध्यमेन ब्रूमः। तर्हि तादृशं कष्टं सोढ्वा अपि एते अत्र समागताः सन्ति। अतः तादृशानाम् आचार्याणां पुनः एकवारम् अभिनन्दनं तथा च कार्तज्ञं विनिवेद्य इदानीं साक्षादेव तावत् एतेषां स्वागतं कर्तुम् अहं नरेश, अच्छा इदानीं स्वागतं भव आचार्य। अस्माकं खलु तावत् इयं परम्परा अस्ति, मनसा वाचा कर्मणा अस्माभिः स्वागतं कर्तव्यं। तर्हि वाचा स्वागतं मया प्रकल्पितमेव, तर्हि कर्मणा अपि तेषां स्वागतं मनसा स्वागतं तदानीं परिकल्पितं यदा एतेषाम् आगमनम् अस्माभिः सुनिश्चितं कृतं यत्र एते आगच्छेयुः इति। तदा मनसा तावत् स्वागतं विहितम्, इदानीं तावत् वाचा स्वागतम्, इदानीं कर्मणा अपि स्वागतं भवेत्। तदर्थं तावत् इदानीं नरेश सिंह महोदयानेव साक्षात् अनुबन्धे अत्र आगत्य भवन्तः अपि आचार्यः। अच्छा, माल्यार्पणं मया क्रियते। अच्छा, साक्षात्
जैसे आप आ जाइए ना एकदम कर दीजिए, अरे आप आचार्य हैं। इसको हम तीनों कर देते हैं। आइए ये अभिषेक आप भी आइए, अभिषेक आप आइए, आप आप भी आ जाइए ना। अरे अभिषेक मेरा भी फोटो आ जाएगा। मेरा तो पीछे से एक तावत जन्म एक बार हाँ जन्म एक बार हम दूंगा है ऐसे तावत जन्म खाते हैं। आचार्याणां विषयः तावत् निर्धारितः विषयः अस्ति, विशिष्टं व्याख्यानमस्ति। आचार्याणां विशिष्टं व्याख्यानमस्ति, अतः अस्माभिः सर्वैः एवम् अपि परिकल्पितमस्ति यत् विशिष्टं व्याख्यानं यद् भवेत्, यथा अस्माभिः अध्ययनं विधाय किञ्चित् अवगतमस्ति तथा भवतामपि विकासः भवेत्, भवन्तः अपि तादृशान् परिष्कारान् पठेयुः इति धिया तावत् परिष्कारांशोऽपि अस्माभिः निर्णीतः अस्ति यत् परिष्कारांशस्यापि भवतां समेषां ज्ञानं भवेत्। तदर्थं परिष्कारांशः आचार्याय दत्तः अस्ति, तथा च ते परिष्काराः सन्ति अनलविधौ। अच्छा र प्रत्याहारः अथ च अनलविधौ इति विषयद्वयं तावत् आचार्याय दत्तमस्ति। अतः र प्रत्याहारम् आदाय अद्य मन्ये एतेषां विशिष्टं व्याख्यानं द्वयं श्रोष्यामः। अतः इदानीं साक्षात् आचार्याणामेव पार्श्वे गच्छामि, ते तावत् अस्माकं समेषां मार्गदर्शनं कुर्वन्तु, अथ च भवतः सर्वान् अध्यापयन्तु, पाठयन्तु। अखंडानंद बोधाय विश्वसंतापहारिणे सच्चिदानंद रूपाय तस्मै श्री गुरुवे नमः। ध्येयं सदा परिभवग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्थियं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम्। इदं महत् सौभाग्यं यत् केन्द्रीय संस्कृत विश्वविद्यालयस्य ये संरक्षकाः कुलपतयः तैः एतादृशः कार्यक्रमः अत्र अनुष्ठितः, अतः तेभ्यः प्रणामाः समर्प्यन्ते। अस्य समग्र कार्यक्रमस्य ये संयोजकाः अस्माकं आत्मीयाः अनुजाः महान्तः वैयाकरणाः विद्या ददाति विनयं विनयस्य प्रतिमूर्तयः परम श्रद्धेयाः प्रोफेसर विष्णु पांडे महोदयाः एवमेव अत्र विदुषी किरण महोदया तथैव अस्माकम् आचार्याः अभिषेक महोदयाः अत्र उपस्थिताः अध्येतारः विद्वांसः विदुष्यश्च अत्र भवतां समेषां हार्दिकम् अभिनन्दनं स्वागतं वन्दनं च अस्माभिः क्रियते। इदानीं शास्त्र समर्चा अस्माभिः प्रारभ्यते। शास्त्राध्ययनमपि शब्दब्रह्मणः समर्चा वर्तते इति धिया अस्माभिः
शास्त्रं पठ्यते, पाठ्यते, श्रूयते च। अद्य विषयः वर्तते रा-प्रत्याहारः। तत्र प्रत्याहार विधायकं सूत्रं किं वर्तते? आदिरन्त्येन सहेतम् इति सूत्रम्। अनेन सूत्रेण विधीयमाना संज्ञा का वर्तते? अच अच संज्ञा, अण संज्ञा। अनेन सूत्रेण का संज्ञा विधीयते? अच संज्ञा, अण संज्ञा इति। तथैव आसंज्ञापि भवति। यथा आदिरन्त्येन सहेता इति सूत्रेण विधीयमाना संज्ञा अच संज्ञा अण संज्ञा भवति, तथैव आसंज्ञा इत्यपि भवति। आसंज्ञा विधीयमानं सूत्रं किं वर्तते? अणुदित् सवर्णस्य चाप्रत्ययः। तत्र अ इति अष्टादशानां संज्ञा। तर्हि आ इत्यपि संज्ञा, असंज्ञिनः के सन्ति? अष्टादश अकाराः। तत्र उभयोः भेदः। आ इति संज्ञा, परञ्च अस्याः संज्ञायाः नाम प्रत्याहारो नास्ति। तत्र संज्ञात्वं वर्तते, किञ्च अणुदित् सवर्णस्य चाप्रत्ययः इति सूत्रेण विधीयमाना या संज्ञा, तस्याः संज्ञायाः नाम प्रत्याहारः नास्ति। किञ्च आदिरन्त्येन सहेता इति सूत्रेण विधीयमाना या संज्ञा, तस्याः संज्ञायाः नाम प्रत्याहारः। कथम्? यतोहि तत्र आदिरन्त्येन सहेता इति सूत्रेण अन्त्येन इता सह आदिः उच्चार्यमाणः, सः स्वघटकसमुदायस्य समुदायघटकस्य ये वर्णाः तेषां संज्ञा विधीयते। यथा अच प्रत्याहारः। अत्र प्रश्नो भवति, आदित्वेन कः प्रत्याहारः भवितुं शक्नोति? आदिमः कः प्रत्याहारः स्यात्? तत्र लान्त घटित सर्वेपि प्रत्याहाराः भवितुं शक्नुवन्ति। वल रल झल शल इत्यादयः प्रत्याहाराः भवितुं शक्नुवन्ति। तर्हि आदिमः प्रत्याहारः कः स्यात्? तदा उच्यते यदि वल प्रत्याहारः स्यात्। यतोहि लकारस्य संज्ञा अस्माभिः हलन्त्यम् इति सूत्रेण हल इति सूत्रं यद् वर्तते तस्य संज्ञा विधीयते। तर्हि आदिमः प्रत्याहारः कः भवितुं शक्नोति? वल इत्यपि भवितुं शक्नोति, हल इत्यपि भवितुं शक्नोति। लकारान्त घटित कश्चनपि प्रत्याहारः भवितुं शक्नोति। तर्हि आदित्वं कस्य स्यात्? तदा उच्यते यदि आदिमः वल प्रत्याहारः क्रियते, तदा वल प्रत्याहारे यकारस्यापि ग्रहणं स्यात्। कपय इति अनुबन्धभूतः यः यकारः तस्यापि ग्रहणं स्यात्। तर्हि वल प्रत्याहार हल प्रत्याहार इत्युभयोः पर्यायतापत्तिः। यतोहि हल प्रत्याहारेऽपि ते वर्णाः सन्ति, वल प्रत्याहारेऽपि ते वर्णाः भविष्यन्ति। वल प्रत्याहारे यकारो न भवति। यदि आदिमः प्रत्याहारः वल प्रत्याहारः स्यात्, तदा यकारस्यापि तत्र ग्रहणं कर्तुं शक्यते। कथं? तस्य संज्ञा विधायकं किमपि सूत्रं तदानीं नास्ति। अतएव आदिमः हल प्रत्याहारः अस्माभिः व्यवस्था दृष्ट्या, यदि एकमेव एकैव प्रत्याहारः स्यात्, वल इत्येव स्यात्, हल प्रत्याहारः मास्तु, तदा उच्यते नहीं। उभयोः पृथक् पृथक् प्रयोगः भगवता पाणिनिना कृतः। आर्धधातुकस्य बलादेः हलि च। तर्हि ज्ञायते यत्
उभयोः पार्थक्यम् अस्ति, उभयोः प्रयोगभेदः अस्ति, कार्यभेदः अस्ति। अतः उभौ अपि प्रत्याहारौ ग्राह्यम्। एतत् सामर्थ्यात् अस्माभिः कल्प्यते आदिमः प्रत्याहारः हल प्रत्याहारः चेत् स्यात् तदा सर्वा व्यवस्था साधुतया भविष्यति। हल प्रत्याहारे सति किं भवति? अन्तिम वर्णानां संज्ञा भवति। इदानीं विचार्यते हल प्रत्याहारस्य यदा सिद्धिः जाता तदनन्तरं हलन्त्यमिति सूत्रेण अन्तिमः यः हल वर्णः तस्य एक संज्ञा भवति, तेन अच इत्यादि प्रत्याहाराणां सिद्धिर्भवति। अच प्रत्याहारस्य यदा सिद्धिः भवति तदा अनुनासिक अकारस्यापि इति संज्ञा भवति। अच प्रत्याहारस्य सिद्धिः कथं स्यात्? केन सूत्रेण अच प्रत्याहारस्य सिद्धिः भवति? तदा किं सूत्रं वर्तते? आदिरन्त्येन सहेता। अन्त्येन इता सह आदिः। अन्त्येत कः वर्तते? चकारः। कस्य चकारः? एऔच इति सूत्रघटकचकारः। आहोस्विक इको यणचि इत्यत्र अच घटकचकारः। अन्त्येत चकारः कः वर्तते? तत्र यदि एऔच चकारः स्यात् तदा इदं सूत्रमस्ति, तस्य इति संज्ञा भवति। अच इत्यत्रापि चकारः वर्तते, अस्यापि इति संज्ञा स्यात्। अस्य इति संज्ञा अन्त्यं फल वर्तते, अस्यापि इति संज्ञा स्यात्। परञ्च अस्य इति संज्ञा न भवति। कथं न भवति? हलन्त्यम् इति सूत्रेण इति संज्ञा विधीयते। हलन्त्यं सूत्रस्य को अर्थः? उपदेशे अन्त्यं हल इति स्यात्। तत्र उपदेशे उपदेशत्वं तत्र इको यणचि इत्यत्र अचि उपदेशत्वं नास्ति। कथम् उपदेशत्वं नास्ति? उपदेशः अज्ञात स्वस्वरूप ज्ञापकोच्चारण विषयीभूतः। अर्थात यह स्वरूपस्य बोधकः भवति स एव उपदेश पदार्थः। यह आनुपूर्व्याः बोधकः स एव उपदेश पदार्थः। यथा अच इत्यनेन आनुपूर्व्याः बोधो न भवति, अकार चकार इति घटित पदस्य बोधो न भवति, अपितु अ इ उ इत्यादि स्वरवर्णानां बोधो भवति। तर्हि स्वरूपस्य बोधाभावात् अच इति उपदेशः नास्ति। अतः अच घटकचकारस्य संज्ञा न भवति। एऔच इति स्वरूपबोधकं सूत्रम्, अतः अत्र इति संज्ञा विधीयते। तर्हि अन्ते इति कः वर्तते? एऔच इति चकारः। तर्हि एऔच इति अन्ते तत्सहितः आदिः कः वर्तते? ऐ उण् इति अकारः। एऔच इति सूत्रघटकचकारेण सहितः कः वर्तते? ऐ उण् सूत्रघटक अकारः वर्तते, न तु अच वर्तते। अच घटक अकारः। अतः तत्र कश्चन तादृशः परिस्कारः अपेक्षितो वर्तते येन उभयोः सामञ्जस्यम्, उभयोः कश्चन सम्बन्धः स्यात्, येन अच इति कथनेन वर्णसमाम्नायस्थवर्णानां बोधः स्यात्। तत्र आदिरन्तेन सहेता इति सूत्रस्य परिस्कारः क्रियते। अतएव व्याकरणदर्शने परिस्कारांशः प्रक्रियांशः अथ च दर्शनांशः परिस्कारः अपेक्षितो भवति। यदा कश्चन सन्देहो जायते तस्य निराकरणाय परिस्कारः अपेक्षितः। अत्र आदिरन्तेन सहिता अस्य सूत्रस्य अर्थः क्रियते अन्त्येत सदृशेन सहितः आदिसदृशः तत् घटितं यत् पदं तत् स्वविशिष्टानां बोधकं भवति। अन्त्येन अन्त्येत अन्त्य इत सदृशः यह आदि सदृशः
एतादृशः यः समुदायः अथवा तद्घटितं यत् पदं तत्पदं स्वविशिष्टानां बोधकं भवति। यथा ए औच इति सूत्रं वर्तते यत्र चकारस्य इति संज्ञा भवति। चकार इति संज्ञकः अस्ति, तत्सदृशः कः वर्तते? अच घटक चकारः। तर्हि अन्त्य इत सदृशः अच घटक चकारः। एवमेव आदिः अ इ उन् इति अकारः वर्तते, तत्सदृशः कः वर्तते? अच घटक अकारः। तर्हि अत्र अन्त्येत सदृशेन सहितः आदिसदृशः इति कथनेन कस्य बोधो भवति? अच इति। तर्हि अयम् अच स्वविशिष्टानां बोधकं भवति। अत्र स्वपदेन किं गृह्यते? अच इति समुदायः गृह्यते। स्वविशिष्टानां स्वविशिष्टं किं वर्तते? अच विशिष्टं यत् वर्तते तस्यैव बोधकः अच इति वर्तते। अच इति प्रत्याहारः वर्तते। अत्र कश्चन सम्बन्धः वर्तते। यथा अस्माकं भवता सह अन्वयः भवति। केन सम्बन्धेन? अस्त्येव, परञ्च स्वसमानाधिकरण्यसम्बन्धेनापि अन्वयः अस्माभिः कर्तुं शक्यते। यतोहि एकस्मिन् अधिकरणे भवान् अपि वर्तते, तस्मिन्नेव अधिकरणे अहमपि अस्मि। अतः स्वसमानाधिकरण्यसम्बन्धेन अस्माकं सम्बन्धः भवता सह वर्तते। तथैव अत्र कः सम्बन्धः? तदा सम्बन्धः उच्यते स्वघटकानुयोगिकसादृश्यप्रतियोगित्वेन विवक्षित वर्णनिष्ठ स्वघटकानुयोगिक सादृश्यप्रतियोगित्वेन विवक्षित वर्णनिष्ठ स्वघटकानुयोगिक सादृश्यप्रतियोगित्वेन विवक्षित वर्णनिष्ठ आद्यवयवता निरूपक समुदाय घटकत्व। पुनः द्वितीयः सम्बन्धः, अयं प्रथमः सम्बन्धः। द्वितीयः सम्बन्धः वर्तते स्वघटकानुयोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अन्त्यावयवता निरूपक समुदाय घटकत्व इति द्वितीयः सम्बन्धः। एतत् उभय सम्बन्धेन स्वविशिष्टं यत् पदं तत्पदं तस्य बोधको भवति। कस्य बोधको भवति? समुदाय घटक वर्णानाम्। अत्र कः अर्थः कृतः आदिरन्त्येन संहिता इति सूत्रस्य? अन्त्येत सदृशेन सहितः आदिसदृशः तद्घटितं यत् पदं बोधकं भवति। वैशिष्ट्यञ्च सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आद्यवयवता निरूपक समुदाय घटकत्वम्। समुदाय घटकत्व। पुनश्च द्वितीयः सम्बन्धः योगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अन्त्यावयवता निरूपक समुदाय घटकत्व इति उभय सम्बन्धेन स्वविशिष्टं पदं यद्भवति तत् कस्य बोधको भवति? स्वविशिष्टानां बोधकं भवति। अर्थात् यथा यत्र सादृश्यं भवति तत्र सादृश्यस्य कश्चन प्रतियोगी भवति, कश्चन अनियोगी भवति। यथा
ए औच इति घटकचकारः तत्सदृशः कः वर्तते? अच घटकचकारः। यथा चंद्र इव मुखम, तत्र चंद्रस्य चंद्रसदृशः कः? मुखम। तत्र प्रतियोगी कः? चंद्रः। अनियोगी कः? मुखम। तत्र चंद्रे का वर्तते? प्रतियोगिता। मुखे का वर्तते? तर्हि प्रतियोगिता निरूपकं किमस्ति? प्रतियोगिता सादृश्यम् आदाय प्रतियोगिता अत्र वर्तते। तत् किमपि स्यात्, परञ्च प्रतियोगिता अनियोगिता कस्मात् कारणात् जाता? सादृश्यात्। तत्र चन्द्रप्रतियोगिकं किमस्ति? सादृश्यं। चन्द्रवत् मुखं यदि अस्य शाब्दबोधः क्रियते तर्हि कः शाब्दबोधः? चन्द्रप्रतियोगिकं मुखानुयोगिकं सादृश्यम्। तथैव अत्रापि एयौच घटकचकारः तत्सदृशः कः? अच घटकचकारः। तर्हि स्वघटकानुयोगिक इत्यनेन किं गृह्यते? स्वघटकानुयोगिक प्रतिपदं प्रतिवर्णं भवान् ध्यानेन तस्य ग्रहणं करोतु। प्रतिपदं प्रतिवर्णम्। अनियोगी अनियोगिक को भेदः? अनियोगिकः किमस्ति? अनियोगिकं सादृश्यं। स्वघटकानुयोगिक किमस्ति? स्वघटकानुयोगिकं किं भवति? सादृश्यम। नहीं समझ रहे हैं? समझ रहे ना? यदि जहां भी इस अर्थ को आप लोग अच्छे से समझ लीजिएगा, और यदि कोई संकोच करेगा हम आपको हिंदी में भी बता देंगे, ठीक है? लेकिन संकोच कोई करेगा नहीं। तो इसको आप हर जगह ये सूत्र आता है। सबसे पहले प्रत्याहार आता है। सर्वादौ प्रत्याहारः आगच्छति। तदा कश्चन पृच्छति अन्ते सदृशेन अन्ते इति यः चकारः, तर्हि तत्रैव प्रश्नः भवति अन्ते चकारः कथं? तर्हि भवान् तत्र अर्थः श्रावणीयः तस्य आदिनन्त्येन सहेत। तर्हि अन्ते स्वघटकानुयोगिक सादृश्य प्रतियोगिक कः वर्तते? स्वपदेन किं गृह्यते? स्वविशिष्टानां संज्ञा। देखिए, इनको बीच बीच में थोड़ी हिंदी बता दो, कायदे से इसको समझ जाए बच्चे, क्योंकि ऐसे थोड़ा सा इन लोगों को वो है ना। स्वविशिष्टानां संज्ञा। तो स्वपदेन कस्य ग्रहणं भवति? यस्य अस्माभिः तत्र चर्चा क्रियते। स्व अर्थात अच इति पदम। स्वपदेन कस्य ग्रहणं? अच इति पदम। तर्हि स्वघटकानुयोगिक स्वपदेन अच। अच घटक अनियोगी कः वर्तते? चकारः। कस्य अनियोगी चकारः वर्तते? सादृश्यस्य। स्वघटकानुयोगिकं यत् सादृश्यं, सादृश्यस्य अनियोगी चकारः। तर्हि स्वघटकानुयोगिक सादृश्य प्रतियोगिकं कुत्र वर्तते? अयोच घटक चकारे। तर्हि अनियोगिता सादृश्यस्य अनियोगिता कुत्र वर्तते? ए औच घटक, ए औच
और अच इति उभयत्र चकारः वर्तते यथा चंद्रवत् मुखम् अस्माभिः उक्तं तत्र सादृश्यस्य चंद्रे का वर्तते चंद्रे प्रतियोगी यस्य सादृश्यं स प्रतियोगी यत्र सादृश्यं स अनुयोगी तथैव यथा चंद्रः सादृश्यस्य प्रतियोगी वर्तते मुखं सादृश्यस्य अनियोगी वर्तते तथैव ए औच चकार सदृशः कः वर्तते अच घटक चकारः तर्हि ए औच घटक चकारः सादृश्यस्य प्रतियोगी वर्तते अच घटक चकारः सादृश्यस्य तत्र अच घटक चकारे किमस्ति अनियोगिता केन संबंधेन स्वरूप संबंधेन एवं ए औच घटक चकारे प्रतियोगिता प्रतियोगिता कुत्र वर्तते चकारे केन संबंधेन स्वरूप संबंधेन ठीक है तो स्वघटकानुयोगिक सादृश्य प्रतियोगित्वेन विवक्षितः यह वर्णः कः वर्णः चकारः ठीक है तो उस चकार में और क्या है अस्त्व है और अंत्यावयव है वो क्या है तो अंत्यावयव है तो उसमें कौन सा धर्म रहेगा अंत्यावयवता अच्छा इस अंत्यावयवता का निरूपक कौन है समुदाय अवयव का निरूपक अवयव बना क्यों अवयव का कारण क्या है समुदाय इसलिए निरूपक कौन होगा ये ठीक है इसलिए तो चकार में जो अंत्यावयवता है उस अंत्यावयवता का निरूपक कौन हुआ निरूपक समुदाय समुदाय देखो अवयव का निरूपक जो है अंत्यावयवता निरूपक आद्यवयवता निरूपक मतलब अंत्यावयवता किस कारण से आई समुदाय था उसका अंत्यावयव बना तब ना उसमें अंत्यावयवता आई तो निरूपक माने कारण हम में अध्यापकत्व है तो अध्यापकत्व का निरूपक कौन है छात्रत्व छात्रत्व के कारण हम में अध्यापकत्व आया ना तो निरूपक माने कारण ठीक है तो चकार अंत्य अवयव बना उसमें अंत्यावयवता आई उसका कारण क्या है समुदाय ठीक है अब ध्यान से समझिए तो स्वघटकानुयोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आद्यवयवता निरूपक कौन हुआ आद्यवयवता निरूपकः कः समुदायः तो स्वघटकानुयोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आद्यवयवता निरूपक समुदाय घटकत्वं कुत्र वर्तते समुदायः कीदृशः समुदायः अ इ उण ऋ ए ओम ऐ औच इति समुदायः समुदाये घटकत्वं घटकः कः वर्तते ए ओ ऐ औ घटकः तत्र घटके किमस्ति घटकत्वं घटके किमस्ति तर्हि स्वनिष्ठ स्वघटकानुयोगिक सादृश्य प्रतियोगित्वेन सादृश्य वदतु सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आद्यवयवता निरूपक समुदाय घटकत्वं कुत्र वर्तते प्रतिवर्णम प्रत्येक वर्ण में समुदाय घटकत्व है अकारादि चांत जो समुदाय है उस समुदाय में प्रतिवर्ण में घटकता है ठीक इसके बाद अभी तो
आद्यवयवता निरूपक समुदाय हमने कहा, दोनों को बांधना है। तो देखिए हमको कहना क्या है, अच यह जो है, अच ये संज्ञा किसमें बैठाना है? अच संज्ञा को अ ई उण से लेकर के ए औच के समुदाय में जो प्रतिघटक वर्ण है उन सब में अच संज्ञा को बैठाना है। और किसी को किसी से जोड़ा जाता है तो कोई एक संबंध बनता है। बिना संबंध के दो वस्तुएं कभी भी जुड़ती नहीं है। मालूम है कि नहीं? संबंध भी दो तरह से होता है। संबंधोपि द्विविधा है। एकः संबंधः वृत्तिता नियामकः संबंधः, एकः संबंधः संबंधिता नियामक संबंधः। कुछ संबंध ऐसे हो सन्ति एतादृशाः संबंधाः, ये वृत्तिता नियामकाः संबंधाः। और केचन संबंधाः संबंधिता नियामक संबंध, अर्थात कुछ संबंध ऐसे होते हैं जो दो पदार्थ को संबंधित कर रहे हैं, और कुछ संबंध ऐसे होते हैं जो एक पदार्थ को दूसरे पदार्थ में आधाराधेय भाव स्थापित कर देते हैं। तो जो आधाराधेय भाव संबंध स्थापित करने वाले संबंध होते हैं, उन संबंध को हम क्या कहते हैं? वृत्तिता नियामक संबंध। और जो हमको आपको जोड़े, जैसे हमने बताया आप भी इस भूमि में हैं, भवान अपि अस्याम भूमौ अहमपि अस्याम भूमौ, तत्र स्वसमानाधिकरण्यम मय्यपि भवत्यपि, तर्हि मम संबंधः भवता सह केन संबंधेन? अयम संबंधः संबंधिता नियामकः। ये हम आपको केवल जोड़ रहा है, ये नहीं कि मैं आपके ऊपर बैठ गया। इसमें हमारा आपका आधाराधेय भाव नहीं हुआ। इसलिए यहाँ पर ये भी संबंध जो है क्या है? अच को क्या कर रहा है? ये इतनी बड़ी कहानी कहने का क्या मतलब है कि हमको जो अच है उस अच को किससे जोड़ना है? अयुण से लेकर ए औच के प्रत्येक वर्ण में अच को जोड़ना है। इस संबंध से ये दो संबंध ऐसे हैं जिन दो संबंधों से अच जो है यह प्रत्येक वर्ण में अन्वित हो जाएगा। वो दो संबंध कौन है? तो देखिए ये संबंध ऐसा हमने क्यों बनाया? ये नैयायिकों की दृष्टि से संबंध है। अनियोगी वृत्ति धर्म नैयायिक संबंध मानते हैं। क्या मानते हैं? अनियोगी वृत्ति जो धर्म है उसको नैयायिक संबंध मानते हैं, क्योंकि ये अनियोगी वृत्ति धर्म बन रहा है जो स्वघटकानुयोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आद्यवयवता निरूपक समुदाय घटकत्व, ये किसमें है? कुत्र अस्ति अयम संबंधः? अकारे इकारे उकारे। ठीक है। तर्हि अच इत्यस्य कुत्र अन्वयः? अकारे। तर्हि अच इति संबंधस्य प्रतियोगी, अ इ उ इति संबंधस्य अनियोगी। संबंधेपि प्रतियोगिता अनियोगिता भवति, अभावेपि प्रतियोगिता अनियोगिता भवति, सादृश्येपि प्रतियोगिता अनियोगिता भवति। अब उसी तरह से जो द्वितीय संबंध क्या था? स्वघटकानुयोगिक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अंतावयवता निरूपक समुदाय घटकत्वम। समुदाय घटकत्व हम त्वम नहीं कह रहे हैं। क्यों? क्योंकि हमको आगे कहना है इति। क्या कहना है? इति। इति कहने में क्या होता है कि पूर्व को हम निर्विभक्तिक प्रयोग कर देते हैं। ठीक है। इसलिए समुदाय घटकत्व इति उभय संबंध है। इस दो संबंध से, ये दो संबंध किसमें है? ये दो चीज किसमें है? ये दो चीजें हम समुदाय घटकत्व ये किसमें है?
हाँ, प्रत्येक कर्म। यही अनियोगी है, इसमें रहने वाला यही धर्म हो गया, और यही धर्म को लेकर के अच जो है इसमें अन्वित हो गया। ठीक है, तो अब जो है अच किसका बोधक हुआ? संबंध द्वयेन अच जो है किसमें बैठ, हाँ समुदाय, हाँ समुदाय घटकत्व का बोधक है अच। स्वविशिष्टा नाम बोधकम, हमने पहले क्या कहा है कि अंत्येत सदृशेन सहिता आदिशंसः यत्पदम तत्पदम स्वविशिष्टा नाम बोधकम। तो स्व माने अच पद, अच पद किसका बोधक है? अच विशिष्टा नाम बोधकम। तो अच विशिष्ट कहा? प्रतिवर्णम, तर्हि अच इति प्रतिवर्णम बोधकम। ये अयम पदार्थ अवबुद्धः सम्यक्तया। तो ऐसे आपको प्रत्याहार बनाना है। अब बात क्या आ रही है कि आपने प्रत्याहार तो बनाया, प्रत्याहार इसी तरह से पूरण रपरः इदम इदम सूत्रम वर्तते। किम सूत्रम? पूरण रपरः इति सूत्रम वर्तते। अत्र प्रयोगद्वयं वर्तते। कः प्रयोगः? तवलकारः कृष्णर्धि। तर्हि उः कस्य रूपं? ऋकारस्य। अथ च लृकारस्य। उः ऋकार षष्ठ्येक वचनेन। तर्हि ऋकार लृकारयोः स्थाने यः अण् भवति, सः अण् कस्य बोधको भवति? सः अण् रपरः सन्नेव प्रवर्तते। रपरः, तर्हि रपदेन र ल इति उभौ वर्णौ ग्राह्यौ, तत्र अथवा रकार एव ग्राह्यः, लकारः इत्यस्य बोधः कथं स्यात्? तत्र भाष्यकारेण लपरत्वं वक्ष्यामि इति वचनम् उक्तम्। भाष्यकारेण किम् उक्तम्? लपरत्वं वक्ष्यामि इति भाष्यकारेण उक्तम्। तस्य व्याख्या श्रीमद्भिः भट्टोजी दीक्षितैः प्राच्यैः व्याख्या का कृता? रा प्रत्याहार रूपेण पठिष्यामि या व्याख्यास्यामि। रा प्रत्याहार रूपेण व्याख्यास्यामि। लपरत्वं वक्ष्यामि अस्य वचनस्य वाक्यस्य व्याख्या भट्टोजी दीक्षितैः का व्याख्या कृता? व्याख्यास्यामि। श्रीमद्भिः नागेश भट्टैः अस्य वचनस्य व्याख्या कृता का कृता? लकारं पठिष्यामि। पूरण रलपरः इति पठिष्यामि। तर्हि एकः आचार्यः प्रत्याहारं रा प्रत्याहारम् इति स्वीकरोति, द्वितीयः आचार्यः रा प्रत्याहारं न स्वीकरोति। तत्र यः आचार्यः श्री नागेशभट्टः तत्र तेन कारणं दीयते यत् रा प्रत्याहारः नास्ति। तत्र आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः। अर्थात शंका भवति यत् अच प्रत्याहारे अनुबंधानां ग्रहणं भवति न वा? अच प्रत्याहारे अनुबंधानां ग्रहणं भवति न वा? तदा उच्यते आचारात्, अर्थात पाणिनेः तथा व्यवहारात् अस्माभिः ज्ञायते यत् अच प्रत्याहारे अनुबंधानां ग्रहणं न भवति। कीदृशः व्यवहारः भगवतः पाणिनेः? अनुनासिक इति। अनुनासिक इत्यत्र कीदृशः व्यवहारः? यदि अच प्रत्याहारे अनुबंधानां ग्रहणं स्यात् तदा ककारस्यापि ग्रहणं स्यात्। ककारे अचि परे
अनुनासिक इत्यत्र सकारोत्तरीकारस्य यण् स्यात् अनुनास्यक इति स्यात् तथा विधः आचार्यः व्यवहारः न कृतः अतः अस्माभिः ज्ञायते यत् अच् प्रत्याहारे अनुबन्धानां ग्रहणं न आचारः अप्रधानत्वात् अत्र अप्राधान्यं वर्तते अनुबन्धे कथम् अप्राधान्यं यतोहि आदिरन्तेन सहेता इति सूत्रेण अस्माभिः प्रत्याहारः साध्यते तत्र अन्त्येन इता सह अत्र अन्त्येन इत्यत्र अन्त्येन इता इत्यत्र तृतीया वर्तते केन सूत्रेण तृतीया सहयुक्ते अप्रधाने तत्र सहयोगे अप्रधाने तृतीया भवति तस्य तर्हि कस्य अप्राधान्यम् अन्त्येन इता इत्यत्र अप्राधान्यं वर्तते कथं भवद्भिः ज्ञायते अत्र अप्राधान्यं नहीं अप्राधान्यं कथम् अप्रधाने तृतीया विधीयते तर्हि अन्त्येन इता सह इत्यत्र अप्राधान्यं वर्तते कथं ज्ञायते तत्र यस्य साक्षात् क्रियायाम् अन्वयः तस्य प्राधान्यं यस्य परम्परया अन्वयः स्यात् तस्य अप्राधान्यं तर्हि अन्त्येन इता सह आदिः मध्यगानां स्वस्य च बोधो अत्र क्रिया का वर्तते बोधक्रिया बुधधात्वर्थ क्रिया तस्यां क्रियायां साक्षात् कस्य अन्वयः भवति आदिः बोधकः अन्त्येन इता इत्यस्य कुत्र अन्वयः आदौ साधु अतीव प्रतिभावन्तः छात्राः तर्हि अन्त्येन इता सह आदिः तर्हि अन्त्येन इता इत्यस्य आदिः इत्यत्र प्रातिपदिकार्थे अन्वयः भवति न तु क्रियायाम् अन्वयः अतः अन्त्येन यस्य क्रियायाम् अन्वयः न स्यात् तस्यैव अप्राधान्यं भवति यस्य साक्षात् क्रियायाम् अन्वयः स्यात् तस्य किं भवति तर्हि आदिः इति प्रधानं वर्तते अन्त्येन इता इति अप्रधानं वर्तते तर्हि सहयोगे अप्रधाने तृतीया विधीयते तर्हि अन्त्येन इता सह आदि तथा अत्र अप्रधाने प्रधानाप्रधानयोः कस्य ग्रहणं भवति अप्रधानस्य ग्रहणं भवति इति कथनेन अत्र आदिः इत्यस्य बोधः भवति अन्त्येन इता इत्यस्य प्रत्याहारे ग्रहणं न भवति अप्रधानत्वात् द्वितीयः हेतुः तृतीयः हेतुः कः वर्तते लोपश्च बलवत्तरः अत्रैव शास्त्रार्थः विद्यते लोपश्च बलवत्तरः अर्थात् यदा संज्ञा भवति तदा तस्य लोपः भवति लोपत्वात् तस्य प्रत्याहारे बोधो न भवति अत्र उच्यते यत् तृतीय यदि रप्रत्याहारः स्वीक्रियते तदा श्रीमता नागेशभट्टेन उक्तं तृतीय हेतोः अव्यापकत्वापत्तिः इति दोषः वर्तते अनुमितिः द्विधा भवति पक्षतावच्छेदकावच्छेदेन अथ च पक्षतावच्छेदक सामानाधिकरण्येन एकस्मिन् पर्वते चेद अनुमितिः क्रियते तदा पक्षतावच्छेदक सामानाधिकरण्येन अनुमितिः वर्तते पर्वतत्वावच्छेदेन सकल पर्वते चेद अनुमितिः क्रियते तदा इयम् अनुमितिः पक्षतावच्छेदकावच्छेदेन अनुमितिः भवति तत्र पक्षतावच्छेदकावच्छेदेन अनुमितौ किं प्रयोजनं कस्य हेतुः तत्र लाघवं साकल्येन एकत्रैव एका अनुमितिः भवति तया अनुमित्या साध्यस्य बोधो भवति सकल साध्यस्य अथवा यावन्तः पक्षाः वर्तन्ते तेषु सर्वेषु पक्षेषु साध्यस्य बोधो भवति यथा अनुबन्धाः अनेकाः सन्ति इदानीं विचार्यते यदि राप्रत्याहारः कथं सेत्स्यति तत्र प्रत्याहार सिद्धौ तस्य अपेक्षा अन्त्येन इता सह आदिः तत्र अन्त्य इति स्यात् अत्र
र प्रत्याहारे अन्ते संज्ञकवर्णः वर्तते। तत्र अत्र अन्त्यत्वम् आदित्वं विवक्षितं वर्तते। अयं समुदायः, अस्मिन् समुदाये अयम् आदिः अयम् अन्त्यः, परञ्च अन्त्यत्वम् आदित्वं किमस्ति, मया किमुक्तं, विवक्षितं वर्तते। यदि अत्रैव अयं समुदायः परिकल्प्यते तदा अयम् आदिः अयम् अन्त्यः। यदि अयं समुदायः, तर्हि आदित्वम् अन्त्यत्वम् इति विवक्षितं वर्तते। तथैव अत्रापि लण घटक लकारोत्तरवर्तीयः अकारः हयवरट लण रट ल इति समुदायः वर्तते। अस्मिन् समुदाये अन्त्यः कः, लकारोत्तरवर्तीयकारः, तस्य इत् संज्ञा भविष्यति। इत् संज्ञा केन सूत्रेण भवति, अनुनासिक, तत्र अनुनासिकत्वं वर्तते। लणसूत्र घटक अकारे अनुनासिकत्वं वर्तते, अतः लकारोत्तरवर्ती अकारेण सह उच्चार्यमाणः वर्णः कः, रेफः। कस्य रेफः, वरट इत्यत्र तत्र वर्णद्वयं किं निद्रा बाधते। समझने में कुछ वो लग रहा है क्या, रस नहीं मिल रहा है ना। नींद तभी आती जब रस नहीं मिलता। तो जल पी लो। नहीं ठीक है, वो निद्रा तब भी आती जब बहुत मन तल्लीन हो जाता है सुनने में, तब भी होता है, ध्यान लगने लगता है। हाँ, तो यहाँ पर जो है रा प्रत्याहारी की मस्ती अन्त्ये तो लकारोत्तरवर्ती अकारः तेन सहितः रा इति सः मध्यगानां रलयोः बोधकः इति। अत्र यदि लकारोत्तरवर्ती अकारः अनुनासिकः वर्तते तदा हल् प्रत्याहारः अस्माभिः साध्यते। हल् प्रत्याहारे किं भविष्यति, लकारोत्तरवर्ती अकारस्यापि ग्रहणं भविष्यति। कथं कथं तस्य इत् संज्ञा न भविष्यति, यतोहि आदिः प्रत्याहारः कः वर्तते, हल् प्रत्याहारः। यदा हल् प्रत्याहारः सेत्स्यति तदनन्तरमेव अच् प्रत्याहारस्य सिद्धिर्भविष्यति। कथं, यतोहि हल् प्रत्याहारस्य सिद्धेरनन्तरमेव अच् प्रत्याहारस्य सिद्धिः भविष्यति। कथं, हलन्त्यमित् सूत्रेण अयुण् घटकड़कारस्ते एवं घटकड़कारस्ते चकारस्ते ककारस्ते हलन्त्यमित् सूत्रेण इत् संज्ञा यदा विधीयते तदानीमेव अच् प्रत्याहारस्य सिद्धिर्भविष्यति। तर्हि उपदेशे अयनुनासिक इत् सूत्रस्य अच् पदार्थज्ञानाय आदौ हल् पदार्थज्ञानम् अपेक्षितं वर्तते। अतः प्राथम्येन हल् प्रत्याहारस्य अस्माभिः सिद्धिः क्रियते। हल् प्रत्याहार ज्ञानानन्तरम् अच् प्रत्याहारस्य ज्ञानं। यदा हल् प्रत्याहारस्य सिद्धिः क्रियते तदानीं तु अच् प्रत्याहारः नास्ति। तदानीम् उपदेशे अयनुनासिक इति सूत्रस्य अत्र हल् प्रत्याहार लणसूत्र घटक अकारे प्रवृत्तिर्न भविष्यति, तस्य संज्ञा न भविष्यति। अतः हल् प्रत्याहारे अकारस्यापि ग्रहणं भविष्यति। तर्हि हल् पदबोध्यः अकारोऽपि भविष्यति। तदा किं भविष्यति, हलि इति मत्वा यत्किमपि कार्यं भवति तत् माम् आंस्त्रायस्व, अत्र माम् इत्यत्र मकारस्य अनुस्वारो भविष्यति। सोस्ति, तत्र एतत् तदोः सुलोपो एतत् तदः एतत् तद् शब्दाभ्यां परः यः सकारः तस्य लोपः स्यात्। हलि परे अत्र अस्ति अकारः हल् अस्ति, यतोहि हल् प्रत्याहारे अकारस्यापि ग्रहणं वर्तते। अयं दोषः। एवं तृतीये यद् आचार्येण महाभाष्यकारेण उक्तम् आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः इत्यत्र तृतीयः हेतुः वर्तते। तत्र तृतीये हेतौ अव्यापकत्वापत्तिः। अत्र अनुबन्धत्वं तत्र वर्तते। अनुबन्धाः
कीदृशाः भवन्ति? तत्पश्चात् वक्ष्यामि। अनुबन्धाः कीदृशाः भवन्ति? अस्माकं पक्षः प्रश्नः कः? प्रत्याहारजन्यबोध विषयः भवति अथवा विषयाभाववन्तः अनुबन्धाः भवन्ति? अनुबन्धाः प्रत्याहारजन्यबोध विषयत्वाभाववन्तः। हेतुः कः? तस्य लोपः इति शास्त्रीयोद्देश्यतावच्छेदकाक्रांतत्वात्। अर्थात अनुबंध जो होते हैं, देखिए साध्य, हेतु, पक्ष, तीन चीजें हैं। हमने क्या कहा कि यहाँ हम जो अनुमिति कर रहे हैं वह अनुमिति किस प्रकार की हो रही है? पक्षतावच्छेदकावच्छेदेन। अर्थात पक्षतावच्छेदकः कः? अनुबंधत्वम्। पक्षः अनुबंधः, पक्षता अनुबंधे, पक्षतावच्छेदकः अनुबंधत्वम्। तर्हि अनुबंधत्वावच्छिन्नाः के सन्ति? सकल अनुबंधाः। यावन्तः अनुबंधाः, तर्हि अनुबंधत्वेन सकल अनुबंधे अनुमितिः क्रियते। तर्हि पक्षतावच्छेदकावच्छेदेन अर्थात अनुबंधत्वेन सकल अनुबंधे समेपि अनुबंधाः कीदृशाः? प्रत्याहारजन्यबोध विषयत्वाभाववन्तः। हेतुः कः? तस्य लोपः इति शास्त्रीयोद्देश्यतावच्छेदकाक्रांतत्वात्। अर्थात सर्वस्मिन् अनुबंधे हेतुः वर्तते। कः हेतुः? तस्य लोपः इति शास्त्रीयोद्देश्यतावच्छेदकाक्रांतत्वम्। अयं हेतुः सर्वत्र वर्तते। तस्य लोपः इति शास्त्रस्य उद्देश्यभूतः कः? तस्य लोपः, इस सूत्र का उद्देश्य कौन है? उद्देश्य कौन है? और विधेय क्या है? अच्छा बताइए, उद्देश्य इत संज्ञा है? ध्यान से बताइएगा आप लोग। देखिए पहले ही सूत्र है ये, इदं प्रथमं सूत्रम अस्ति। प्रारंभिक है तस्य लोपः लक्कौमुदी का। इसमें उद्देश्य क्या है? कौन बताएगा? तुम बताओ बेटा। उद्देश्य क्या है? उद्देश्य बताइए, उद्देश्य क्या है? शाबाश, वर्ण है। इत संज्ञा नहीं है। इत संज्ञा अलग है और इत संज्ञक वर्ण अलग है, दो चीजें हैं, है ना? तो लोप किसका आप करते हो? कस्य लोपो भवति? यस्य इत संज्ञा भवति तस्य वर्णस्य लोपो। तर्हि तस्य लोपः इति शास्त्रीयोद्देश्यता कुत्र वर्तते? वर्णे। इत संज्ञावान् वर्णः इति, अर्थात इत संज्ञकः वर्णः। तर्हि उद्देश्यता कुत्र? इत संज्ञावति वर्णे। इत्थं वदति। इत संज्ञावति वति कथनेन वर्णस्य लोपः। तर्हि उद्देश्यता कुत्र? उद्देश्यतावच्छेदकः कः? आपने उद्देश्यतावच्छेदक, अवच्छेदक कौन बनता है? विशेषण। अवच्छेदक कौन बनता है? तो आप ये ध्यान से देखिए कि इत संज्ञावत वर्ण, इसमें विशेष्य क्या है? इत संज्ञावत, ये विशेष्य है। इत संज्ञावान माने ही वर्ण, है ना? इत संज्ञा वाला कौन है? इत संज्ञावान वर्ण। तो उद्देश्य जो है इत संज्ञावान वर्ण या इत संज्ञावान बोल दी। तो उद्देश्य, उद्देश्यता उसमें, और इत संज्ञावान में विशेषण कौन है? इत संज्ञा। देखिए इत संज्ञावान में दो चीज है, एक इत संज्ञा और दूसरा इत संज्ञा वाला। संज्ञा और संगी दो हुए ना, एका संज्ञा परा संगी।
तो संज्ञा क्या है? संज्ञा किमस्ति? विशेषणम। तर्हि इत्संज्ञावत् या इत्संज्ञावान् वर्णः। तो इत्संज्ञावान् इति विशेष्यम। और विशेषणम किम? इत्संज्ञा विशेषण। तो जो विशेषण है उसको हम बोलते हैं अवच्छेदक। विशेषण को क्या बोलते हैं? तो तस्य लोपः, इस शास्त्र का उद्देश्य कौन है? इत्संज्ञावत्। ऐसे बोले तब क्लियर हो। इत्संज्ञावत् वर्ण। और उद्देश्यता किसमें है? इत्संज्ञावत् में। उद्देश्यता वच्छेदक कौन है? इत्संज्ञा। जैसे आप बोलते हो नीलो घटा, तो घट क्या है? विशेष। विशेषता किसमें है? विशेषता वच्छेदक माने घट में रहने वाला जो विशेषण है उसको भी कह सकते हैं। तो विशेषता वच्छेदक जो है घटत्व भी हो सकता है, अथवा घट में जो विशेषण है। नील गुण विशिष्ट, तो नील गुण ये भी विशेषण है, इसको ही बोल सकते हैं। ठीक है। तो वैसे ही तस्य लोपः, इस शास्त्रीय, देखिए हम आपको इसलिए बता रहे हैं कि इसको आप एकदम अलग अलग समझ लेंगे तो हर जगह आपको अच्छा रहेगा। तो तस्य लोपः इति शास्त्रीयोद्देश्यतावच्छेदकता कुत्र अस्ति? इत्संज्ञायाम्। ठीक है। तस्य लोपः इति शास्त्रीयोद्देश्यतावच्छेदका क्रांतत्वात्। अब देखिए, तस्य लोपः इति शास्त्रीयोद्देश्यतावच्छेदका क्रांतः कः भवति? यस्य इत्संज्ञा भवति, यस्य इत्संज्ञा भवति सः तस्य लोपः इति शास्त्रीयोद्देश्यतावच्छेदका क्रांतः भवति। अर्थात जिसकी संज्ञा हम कर देते हैं उसका क्या होता है? वहां पर जो है तस्य लोपः से उसकी संज्ञा करते हैं। ठीक है। तो तस्य लोपः की प्रवृत्ति कब होती है? इस संज्ञायाम सत्याम, इस संज्ञा होने के बाद तस्य लोपः इस शास्त्रीय उद्देश्यता से वह युक्त होता है। आक्रांत माने युक्त होता है। तो तस्य लोपः इति शास्त्रीय उद्देश्यतावच्छेदका क्रांत कौन होगा? वर्ण। और उद्देश्यतावच्छेदका क्रांतत्व, उसमें धर्म रहेगा। ठीक है। तो अब यहाँ पर देखिए कि अभी इस बच्चे ने बताया ना, इत संज्ञा योग्यत्वम अनुबंधत्वम, इत संज्ञकत्वम अनुबंधत्वम, दो बातें हैं। इत संज्ञा योग्यत्वम अथवा इत संज्ञकत्वम। इत संज्ञा योग्यत्वम अर्थात कारणता द्विधा, स्वरूप योग्यता, फलोपधायकता। स्वरूप योग्यता, फलोपधायकता। अर्थात यथा वने यह वंशः वर्तते तत्र बांसुरी इत्यस्य स्वरूप योग्यता वर्तते। यह निर्मितः बांसुरी वर्तते तत्र फलोपधायकता। यथा अहम अध्यापकः पाठयामि, फलोपधायकता वर्तते। भवति स्वरूप योग्यता वर्तते। तर्हि तथैव अनुबंधेपि यत् कुत्रचित् स्वरूप योग्यता, कुत्रचित् फलोपधायकता। यत्र इत्संज्ञा भविष्यति सः अनुबंधः फलोपधायकः भविष्यति। यत्र इत्संज्ञा योग्यता वर्तते तत्र स्वरूप योग्यता वर्तते। तथैव अत्र यः दोषः वर्तते सः दोषः इत्संज्ञा योग्यत्वम् इति पक्षम् आदाय। तर्हि लकारोत्तरवर्ती यः अकारः वर्तते सः अनुबंधः वर्तते इत्संज्ञा योग्यत्वम् इति आदाय। यतोहि इदानीम् अच् प्रत्याहारस्य ज्ञानं न जातम्। अच् प्रत्याहारस्य ज्ञानाभावे तस्य लोपः इति सूत्रस्य प्रवृत्तिर् न भविष्यति। तत्र अनुबंधत्वम् अस्ति, लकारोत्तरवर्ती अकारे योग्यता अस्ति, किंच तस्य लोपः इति सूत्रं न प्रवर्तते। तर्हि अत्र अनुबन्धः इति पक्षः प्रत्याहारजन्यबोध विषयत्वाभाववन्तः। अत्र साध्यं किम्? पर्वतः वह्निमान् धूमात्
अत्र साध्यं किं वह्नि तथैव अत्र बोध विषयत्वाभाववन्तः विषयत्वाभाव प्रत्याहारजन्य बोध विषयत्वाभाव इदं साध्यम् तस्य लोपः इति शास्त्रीयोद्देशतावच्छेदका क्रान्तत्व तर्हि लकारोत्तरवर्ती अकारे अनुबन्धत्वमस्ति पक्षः अयं वर्तते लकारोत्तरवर्ती अकारः पक्षः वर्तते तत्र अनुबन्धत्वमस्ति किञ्च तत्र हेतुः नास्ति यतोहि तस्य संज्ञा न भवति अतः तस्य लोपः इति शास्त्रीयोद्देशतावच्छेदका क्रान्तत्वं नास्ति अतः अत्र भागासिद्धिरूपदोषः भागासिद्धि अर्थात भागे कस्मिंश्चित् पक्षे हेतोः असिद्धिः हेतोः अविद्यमानता भागासिद्धिः अर्थात यह हेतुः कस्मिंश्चित् भागे असिद्धः वर्तते तस्य अभावः वर्तते अयमेव भागासिद्धिरूपदोषः वर्तते तर्हि यत्र हेतौ दोषो भवति स हेतुः अनुमितेः जनको न भवति स हेतुः साध्यबोधको न भवति अतः अत्रापि कः दोषः समागतः अत्र हेतौ अव्यापकता अभूत् अव्यापकता अर्थात पक्षः वर्तते हेतुः नास्ति वस्तुतः हेतौ किं भवति हेतुः साध्यस्य तु किं भवति हेतु साध्ययोः मध्ये कः व्याप्यः कः व्यापकः हेतुः व्याप्यः तर्हि हेतुः यदि व्याप्यः वर्तते तत्र गुण एव वर्तते दोषः कथं तदा उच्यते साध्यापेक्षया हेतुः व्याप्यः स्यात् तद् गुणाधायकः वर्तते यदि पक्षतावच्छेदकावच्छेदेन अनुमितिः क्रियते तदा पक्षम् आश्रित्य यदि हेतौ अव्यापकता भवति अयं हेतुः दोषाधायकः वर्तते न तु गुणाधायकः अतः अयं हेतुः दुष्टः हेतुः अनुमितेः साधको न भवति अतः अव्यापकतापत्ति यत्र समागता अतः रा प्रत्याहारः चेत् न स्वीक्रियते तदा लकारोत्तरवर्ती अकारः अनुनासिकः नास्ति तस्य संज्ञा न भवति तर्हि अयमपि यः शास्त्रार्थविचारः जातः सोऽपि न भविष्यति पुनः उच्यते पाण्डे महोदय यथा पक्षः अनुबन्धः इति संज्ञायोग्यत्वं यथा कर्तुरीप्सितं कर्म इति सूत्रे कर्मसंज्ञा विधीयते काश्यां न गच्छति काशीं गच्छन् पथि मृतः तत्र फलाश्रयत्वेन उद्देश्यत्वेन योग्यता वर्तते तथैव अत्रापि स्यात् संज्ञायाः योग्यता स्यात् अत्रापि योग्यत्वस्य निवेशः स्यात् हेतौ अपि योग्यतायाः निवेशः स्यात् अनुबन्धाः प्रत्याहारजन्यबोधविषयत्वाभाववन्तः यदि संज्ञा योग्यत्वम् अनुबन्धत्वम् अयं पक्षः स्वीक्रियते तदा अनुबन्धाः प्रत्याहारजन्यबोधविषयत्वाभाववन्तः हेतौ यदा नहीं तृतीय हेतु अत्र लोपात् अर्थात लोपेन योग्यत्वात् तदपि वक्तुं शक्यते तत्र नहीं यथा कर्म संज्ञा भवति फलाश्रयत्वाभावे फलाश्रयस्य कर्म संज्ञा विधीयते परन्तु फलाश्रयत्वाभावे योग्यता वर्तते तथैव अत्रापि
अनुबंधा प्रत्याहारजन्य बोध विषयत्वावंता तस्य लोपयत् शास्त्रीय उद्दिष्टावच्छेदका क्रांत योग्यत्वात्। तत्रापि पदाभ्यां नागच्छति, तत्र पदाभ्यां नागच्छति, तत्र कल्पना तादृशी क्रियते प्रयोगम् आश्रित्य, यतोहि लक्ष्यम् आश्रित्य। नहीं, सत्यं भवान् सत्यं वदति। तत् अत्र योग्यता इति निवेशस्य किमपि तादृशं कारणं नास्ति। तर्हि अत्र दोषः जातः। पुनः उच्यते यत् अयं पक्षस्तु भाष्यकारैः हलप्रत्याहारे नोपात्तः। अयं दोषः भाष्यकारेण हलप्रत्याहारे नोपात्तः। कुत्र अयं दोषः? आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः अयम् अच प्रत्याहारम् आश्रित्य अयं प्रश्नः समुदितः। तर्हि अच प्रत्याहारे अयं दोषः वर्तते, न तु हल प्रत्याहारे तैः उक्तं। यदि हल प्रत्याहारेपि लकारोत्तरवर्ती अकारस्य ग्रहणं स्यात् तदा अयम, यतोहि अचो अक्षु हलां हल्सु सजातीय मध्ये सजातीयानामेव ग्रहणम्। अयं प्रश्नः भाष्यकारेण कथम् उद्भावितः? यतोहि अच प्रत्याहारे सजातीय विजातीययोः तत्र मेलनं वर्तते, ईगुण णकारः वर्तते ऋल्। अतः तत्र सजातीय मध्ये विजातीयानां ग्रहणं न स्यात्, तदर्थं भाष्यकारेण उक्तम्। तथैव हल प्रत्याहारेपि लकारोत्तरवर्ती अकारस्य ग्रहणं न भविष्यति। कथं? विजातीयत्वात्। यदि ग्रहणं स्यात् तर्हि भाष्यकारेण तत्रापि शंका उत्थापिता स्यात्। तादृशी शंका भाष्यकारेण न उत्थापिता यत् हल प्रत्याहारे अनुनासिक अकारस्य ग्रहणं भविष्यति। एवं ज्ञायते यत् भाष्यस्य वस्तुतः अयम् अभिप्रायः नास्ति। अर्थात लड़सूत्रस्थ अकारः नहीं प्रत्याहारजन्य बोध विषयत्ववन्तः, विषयत्वाभाववन्तः एव वर्तते, विषयत्वाभाववान् एव अकारः वर्तते इति प्राच्यैः उच्यते। पुनः नव्यैः उच्यते यदि रप्रत्याहारः स्वीक्रियते तदा किं भविष्यति? बहुषु यणपद घटित सूत्रेषु अर्धमात्रालाघवेन य इत्येव उच्येत। यदि यण लकारोत्तरवर्ती अकारः अनुनासिकः स्यात् तर्हि तस्य इत्संज्ञा भविष्यति। तर्हि यण इति प्रत्याहारः मास्तु। कः प्रत्याहारः स्यात्? य प्रत्याहारः। तत्र अन्ते कः? लकारोत्तरवर्ती अकारः, तेन सहितः आदिः य, सः मध्यगानं स्वस्य च बोधको भविष्यति। तर्हि इको यणचि इत्यत्र किं स्यात्? योजि, इको योजि, इको योजि। तथैव सर्वत्र, परञ्च सर्वत्र नागेशभट्टैः तत्र शब्दः लिख्यते बहुषु यणपद घटित सूत्रेषु, न तु सर्वत्र सर्वेषु यणपद घटित सूत्रेषु अर्धमात्रा लाघवम्। यतोहि अस्ति किमपि तादृशमपि सूत्रं वर्तते यत्र यकार कथनेन गौरवमपि भवति। यथा
एक यणः सम्प्रसारणम्। अत्र यणः इत्यस्य स्थाने किं भविष्यति? य इति। तर्हि तस्य य प्रत्याहारः तस्य यणः षष्ठे वचने वर्तते। तर्हि अत्र किं भविष्यति? यस्य अत्र गौरवं वर्तते। अतः बहुषु यणपदघटितसूत्रेषु परञ्च तत्र प्राच्यैः उच्यते यदि भवद्भिः सर्वत्र एवं क्रियते तदा बहुषु स्थलेषु यत्र यकारः वर्तते, किं यत्र यत्र यकारः वर्तते तत्र सर्वत्र या पदेन प्रत्याहारस्य बोधः भविष्यति। किंच यथा यस्य विभाषा यस्येति च, अत्र तु या पदेन प्रत्याहारस्य बोधो न भवति, इकारस्य अकारस्य च बोधो भवति। अतः तत्र व्याख्यानम् अपेक्षितं भविष्यति। अनेन ज्ञायते यत् ळकार घटित एव प्रत्याहारः ग्राह्यः। यदि यकार इति व्यवहारः अस्माभिः क्रियते, या इति प्रत्याहारः स्वीक्रियते, तदा बहुषु स्थलेषु महान् दोषः, तं दोषं वारयितुम् अस्माभिः प्रयासः कर्तव्यः। तदपि ज्ञानगौरवं वर्तते। अतः ळकार घटित एव प्रत्याहारः स्वीकार्यः इति प्राच्यैः उच्यते। प्राच्यैः उच्यते यत् ळकार घटित प्रत्याहारः क्रियते तदा बहुषु स्थलेषु महान् दोषः वर्तते। अतः इत्येव उच्यताम्। अथ च एकः अन्यः अपि पक्षः वर्तते यत् यत्र हेतुः दुष्टः भवति, सः दुष्टः हेतुः साध्यस्य अनुमापको न भवति। परञ्च विश्वनाथ आचार्येण शेखरे लिखितं यत्र सर्वत्र दुष्टः हेतुः साध्यस्य अनुमापको न भवति इति नास्ति। कुत्रचित् साध्यस्य अनुमापकोऽपि भवति। यथा अयं वृक्षः द्रव्यम्, अयं वृक्षः द्रव्यम् कपिसंयोगात्। अत्र कपिसंयोगः यः हेतुः वर्तते सः हेतुरपि पक्षतावच्छेदकावच्छेदेन अत्र अनुमितिः क्रियते। अत्र कपिसंयोगः मूलावच्छेदेन कपिसंयोगः वृक्षे वर्तते, शाखावच्छेदेन कपिसंयोगाभावः वर्तते, तत्र वृक्षत्वं वर्तते। तत्र हेतोः अव्यापकत्वापत्तिरूपदोषः वर्तते। परञ्च अयं हेतुः कपिसंयोगात् अयं हेतुः द्रव्यत्वस्य साधकः अस्ति। यतोहि कपिसंयोगः अस्ति, अयं वृक्षः द्रव्यम्, अत्र पक्षः कः? अयं वृक्षः। पक्षः अयं वृक्षः। किं साध्यमस्ति? द्रव्यम्। द्रव्यम् उच्यते तत्र द्रव्यत्वं साध्यं। यदा द्रव्यम् उच्यते तदा साध्यं द्रव्यत्वम्। यदि वान् मान् उच्यते तदा ततः पूर्वं यद् भवति तत् साध्यं भवति। तर्हि अयं वृक्षः द्रव्यं कपिसंयोगः। अस्तु, तर्हि ये प्रत्याहार रप्रत्याहारं स्वीकुर्वन्ति ते सन्ति भट्टोजीदीक्षित प्रभृतयः आचार्याः। ते राप्रत्याहारं स्वीकुर्वन्ति। तत्र ये प्रश्नाः सन्ति तान् प्रश्नान् ते निराकुर्वन्ति। आचार्याः ये नागेशभट्टाः सन्ति ते यथा शक्ति खण्डयन्ति, तथापि अत्र खण्डनं मण्डनं नास्ति, अत्र विचारः भवति। तत्र विचारे किं भवति? किमपि तत्त्वं बहिः आगच्छति, अतः
इदानीम् अस्ति यतोहि तत्र कश्चन नूतन सायं पास्यामि। तर्हि अत्रैव पुनः यदि भवतां सर्वेषां प्रश्नं हा एतद् से सर्वान् विदुषः सर्वाश्च विदुषी इत्यस्य द्वितीया बहुवचने किं रूपम्? प्रणम्य अभिनन्द्य आचार्यान् श्रद्धेयान् प्रोफेसर विष्णु पांडे महोदयान् प्रणम्य अभिनन्द्य सर्वान् अत्रैव विरमामि। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। भवतां भवेत् तर्हि भवन्तः प्रष्टुं शक्नुवन्ति। यद्यपि आचार्याणां तथा व्याख्यानम् आसीत् यत् प्रश्नान् अपि स्वयं एते उत्थापितवन्तः, समाधानमपि दत्तवन्तः, अतीव सरलतया सरलरीत्या तावत् एते बोधितवन्तः। अतः प्रश्नानाम् अवसरः तावत् 10 स्यात् इति मन्ये, तथापि यदि स्यात् तर्हि वक्तुं शक्नुवन्तः। प्रश्नाः न सन्ति इति कृत्वा मन्ये अतीव सरलरीत्या भवद्भिः पाठितम्। अतः भवद्भ्यः धन्यवादाः, प्रणामाश्च। सन्तु अत्रैव तावत् विरामः।